बालिके न मानयति कश्चन शशिशोकाशुवद्रिकां काम्बीलवासनीं गायत्री तुष्टुप्जागत्यानुष्टुपान्त्या सह बृहतुष्ण्या काकुशोचिभिः साम्यं दद्वा द्विपदा च चतुष्पदा स्त्रीपदा च सकटपदाः विच्छन्दा च छन्दाः शोचिभिः साम्यं दद्वा स्तोमाः स छन्दस आवृतः सा परमारेखा सप्तदेव्याः पूर्वे खां पन्था मधुधीरा अन्नवालेभिरधियो नरसिंहेन ओम जाग्रतो दूरमुदयति दैवं तद्वैवैति दूरंगमं ज्योतिकां ज्योतिरेखां तन्मे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशो मणिखिने जन्ये किरण्वन्ति विदति कुदीराः जतपूर्वं चक्षमन्ता प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु तत्पञ्जानामुच्यते तो धरतस्य ज्योतिरमृतं प्रजासु यस्मान्निदधि किञ्चन कर्मकृत्य तन्मे मनः शिवसङ्कल्पमस्तु येनेतां भूतां भुवनां भाव्यत्पाविग्रीवाग्धर्वां येन सत्यसप्त होता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् शामाजो गुंखि यस्मिन् प्रतिष्ठिता रथना भवि यस्मिन् तकुं सर्वप्रजना तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन मनुष्याने निहरतटिसं जगजिरञ्जाभिष्ठान् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम सहस्रशीरिखा पुरुषा सहस्राक्षा सहस्रपाता स भूमिकुं सर्वतस्पृत्वात्य तथा गुलां पुरुष एवेदकुं सर्वान् यद्भूतं क्षमाभ्यां उतामितशेषानो जतन्नेनाधिरोहते एतावानस्य महिमा तोर्जाया शपुरुखा पादोषि विश्वाभूतार्थिपादश्यामृतां देवी त्रिपादोद्भव उदयपुरुखा पादोषेहा भवत् पुनः ततो विद्वान् विग्रामशासननशने अभि ततो विराट विराजो अधिपुरुखा सजातो